अभिवादये अहमस्मि नारायणदत्तमिश्रः। अत्र भवतां स्वागतम् एतस्मिन् DD न्यूज़ वार्ताप्रसारणे। तावदादौ प्रमुखाः वार्ताः। प्रधानमन्त्री नरेन्द्र मोदी अद्य मन की बात इत्येतेन कार्यक्रमेण स्वविचारान् प्रस्तुयात्। एतद्धि मन की बात कार्यक्रमस्य शृङ्खलायाः 15-तमः क्रमः भवेत्। गृहमन्त्रिणः अमितशाहस्य पश्चिमबङ्गालयात्रा अद्य। राज्ये भाजपा इत्येतस्य दलस्य सदस्यता अभियानस्य कुर्यादसौ तत्र शुभारम्भम्। महाराष्ट्रे कांग्रेस दलेन 16 प्रत्याशिनां तृतीया सूची प्रवर्तिता। महाराष्ट्रे उभयोः महासंयुत्योः अधुना अपि अनेकासन्देषु अस्ति विवादः। स्पेन देशस्य राष्ट्रपतिः पेड्रो साञ्चेज इत्येतस्य अद्य भारतयात्रा अद्य प्रभृति। यात्राक्रमे असौ कुर्यात् प्रधानमन्त्री मोदिनं सम्मिल्य द्विपक्षीयवार्ताः। अथ क्रीडावार्तासु महिला क्रिकेट क्रीडा प्रतियोगितायां भारत न्यूजीलैंड दलयोः मध्ये भवेत् द्वितीया स्पर्धा अद्य। भारतं क्रीडात्रय समन्वितायां श्रृङ्खलायां स्पर्धामेकां विजित्य भजमानमस्ति अग्रत्वम्। प्रधानमन्त्री नरेन्द्र मोदी अद्य मन की बात इत्येतेन कार्यक्रमेण देश-विदेशानां जनैः सह स्वविचारान् प्रस्तुयात्। एतद्धि मन की बात कार्यक्रमस्य शृङ्खलायाः 15-तमः क्रमः भवेत्। कार्यक्रमस्य प्रसारणम् आकाशवाणी दूरदर्शनयोः समस्तवाहिनीभिः प्रसारयिष्यते। एष कार्यक्रमः आकाशवाणी समाचारस्य अन्तर्जालफलके न्यूज़ ऑन AIR ऐप् इत्यत्र चापि प्राप्स्यते। दूरदर्शनसमाचारस्य प्रधानमन्त्रिकार्यालयस्य सूचना-प्रसारणमन्त्रालयस्य च यूट्यूब् वाहिनीषु साक्षादेशः कार्यक्रमः प्रसारयिष्यते इति भवन्तः जानीयुः एव। केन्द्रीय गृहमन्त्री अमित शाहः अद्य पश्चिमबङ्गालस्य यात्रायां भवेत्। असौ तत्र विभिन्नकार्यक्रमेषु भागं गृह्णीयात्। गृहमन्त्री तत्र लैण्डपोर्ट् पेट्रोपोल् इत्यत्र यात्रिभ्यः अन्त्यसंस्थाने भवनस्य मैत्रीद्वारस्य च उद्घाटनं कुर्यात्। अमित शाहः अपराह्णे पश्चिमबङ्गाले भाजपा इत्येतस्य दलस्य सदस्यता अभियानस्य शुभारम्भमपि कुर्यात्। उपराष्ट्रपतिः जगदीप धनखड़वर्यः ह्यः बेङ्गलूरुनगरे सुवर्णभारती महोत्सवे शृङ्गेरी श्रीशारदापीठेन आयोजिते नमः शिवाय इत्यस्मिन् पारायणे मुख्यातिथिरूपेण अध्यक्षतां कृतवान्। एतदवसरे असौ उक्तवान् यत् धर्मः भारतीयसंस्कृतेः मौलिकावधारणा अस्ति, या जीवनस्य समस्तपक्षेषु मार्गदर्शनं करोति। सहैव असौ उक्तवान् यत् एतत् मम सौभाग्यमस्ति यत् अहम् एतदायोजने सम्मिलितः इति। It is my great fortune to be blessed by way of association with this unique event that pristinely captures the cultural and spiritual wealth of Bharat. We are without a parallel. There is no other situation in the world. We are one and only one. And we stand for entire humanity. मथुरायां राष्ट्रीय स्वयंसेवक संघस्य अखिल भारतीय कार्यकारी मण्डलस्य द्विदिवसीयोपवेशने संघप्रमुखं डॉ मोहन भागवतम् अथ दत्तात्रेय होसबाले इत्येतं च समेत्य संघस्य अन्ये अपि वरिष्ठाधिकारिणः कार्यक्रमे भागं गृहीतवन्तः। तत्र दत्तात्रेय होसबाले इत्यसौ वार्ताहरसम्मेलनं सम्बोधयन् निरूपितवान् यत् वयम् इच्छामः यत् बाङ्ग्लादेशात् हिन्दुजनाः न पलायन्ताम् इति। बांग्लादेश के संदर्भ में भारत के सरकार ने तुरंत वहां के हिंदू समेत सभी अल्पसंख्यकों की रक्षा के बारे में कहा ही है। संघ ने भी, हमने उस समय भी वक्तव्य दिया था, वहां के हिंदू समाज वहीं रहेगा, उनको पलायन नहीं करना चाहिए, डटे रहने चाहिए, क्योंकि वो बांग्लाभाषी जो है उनकी भूमि है। तो इसलिए हम चाहते हैं कि वहां से हिंदू पलायन ना करे, लेकिन हिंदू वहां रहने के तो उसकी रक्षा होनी चाहिए। इसलिए सरकार पर भारत ने तो जो कहने का है
विश्व में संयुक्त राष्ट्र संघ से लेकर सभी प्रकार के लोग, वहां लोकतंत्र से लोग जन ठीक से जीने के लिए, रक्षा सम्मान से जीने के लिए व्यवस्था होनी चाहिए। तत्र दत्तात्रेय होसबाले इत्यसौ त्रयोदशाधिक-द्विसहस्रतमाब्दी के वक्फ बोर्ड इत्यत्र विहितं संशोधनम् असम्यक् उक्तवान्। असौ तदनुसारेण वस्तुतः असंवैधानिकरीत्या वस्तुतः समस्त अधिकाराः वक्फ बोर्ड इत्यस्मै प्रदत्तं गताः सन्ति। 2013 तक इसमें विशेष समस्या नहीं थी। 91 में एक बार हुआ, 2013 में अमेंडमेंट किए। जो अमेंडमेंट किए वो वक्फ पर पूरा अधिकार दे दिया, अनक्वेश्चनेबल हो गया। डीएम भी कुछ नहीं कर सकते। भारत के सरकार के, भारत के स्वतंत्र देश के अंदर एक स्वतंत्र इकाई हो गई, वक्फ जो कहेगा वही हो गया। मुस्लिमों के अंदर कई समुदाय वक्फ के ज्यादती से, वक्फ के शोषण से, वक्फ के अन्याय से वो त्रस्त है, इसलिए वो भी इस विषय के कह रहे हैं। तो इसलिए उसके जो अमेंडमेंट के विचार आया है, ठीक है, जब जेपीसी सोचकर जो बनाएंगे, अभी जेपीसी के सामने है, देश की जो भावना और आवाज है उसके अनुरूप इसमें आवश्यक संशोधन करना है, उसको और क्या करना है देखना ही पड़ेगा। महाराष्ट्र विधानसभा निर्वाचनाय कांग्रेसदलेन शनिवासरे प्रत्याशिनां तृतीया सूची प्रवर्तिता। एतस्यां 16 प्रत्याशिनां नामानि सन्ति। दलस्य प्रत्याशिनां सूच्यां खामगांव इत्यतः राणा दिलीपकुमारः, सांगली इत्यतः पृथ्वीराज पाटिलः, दिगरास इत्यतः माणिकराव ठाकरेः, मेलाघाट इत्यतः हेमन्तनन्दा चिमोटेः, गढ़चिरौली इत्यतः च मनोहर तुलसीरामः प्रत्याशिनः सन्ति। एतया सूच्या सह अधुना यावत् 87 प्रत्याशिनां घोषणा कांग्रेसदलेन विहिता। महाराष्ट्रे विधानसभा निर्वाचनानि आलक्ष्य उद्धव समन्वितस्य शिवसेनादलस्य पक्षतः प्रत्याशिनां द्वितीया सूची प्रकाशिता। शिवसेना उद्धव बालासाहेब ठाकरे इत्येतेन हि दलेन ह्यः स्वमुखपत्रे सामना इत्यत्र एषा घोषणा कृता। दलस्य द्वितीयसूच्यां 15 प्रत्याशिनां नामानि सन्ति। धुलेनगरात् अनिल गोटे इत्यसौ, चोपड़ा एससी इत्यतः राजू तडवीः, जलगांव नगरात् जयश्री सुनील महाजनः, अथापि एतैः सह सूच्याम् अन्यानि अपि नामानि सम्मिलितानि सन्ति। भाजपा दलस्य दिल्ली प्रदेशाध्यक्षः वीरेन्द्र सचदेवा इत्यसौ दिल्लीस्थस्य राममनोहर लोहिया चिकित्सालये प्रविष्टः अस्ति। वस्तुतः 3 दिवसेभ्यः पूर्वं प्रदूषिते यमुनाजले स्नानात् परं तस्य स्वास्थ्यं प्रतिकूलम् अभवत्। अथ तस्य शरीरे सततकण्डूतिः प्रवर्धते, उदरे कट्यां च चिह्नानि जायन्ते, श्वासप्रश्वासयोः च समस्याः तस्य उद्भवन्ति। एतस्मादेव ह्यः प्रातः दिल्ल्याः राममनोहर लोहिया चिकित्सालये असौ प्रेषितं गतः। केंद्रीय कृषि मंत्री शिवराज सिंह चौहानः पलालदाहेभ्यः पश्चात् प्रदूषण समस्याः आलक्ष्य ह्यः उच्चस्तरीयम् उपवेशनं कृतवान्। उपवेशनं सफलं कथयन् असौ प्रतिपादितवान् यत् उपवेशने केंद्रीय मंत्री भूपेन्द्र यादवः, भागीरथ चौधरी, उत्तर प्रदेश, पंजाब, हरियाणा, दिल्ली राज्यानां कृषि वन पर्यावरण मन्त्रिणः अथ सम्बद्धानां राज्यानां कृषि सचिवाः, मुख्याधिकारिणः च सम्मिलिताः भवन् इति। असौ उक्तवान् यत् विगतवर्षात् एतद्वर्षं यावत् पंजाब राज्ये पलालदाह प्रकरणे प्रतिशतं 35 मिता, हरियाणा राज्ये च प्रतिशतं 21 मिता न्यूनता जाता इति। सहैव केन्द्रप्रशासनमितः अग्रे अपि देशे पलालदाह प्रकरण नियन्त्रणार्थं पूर्णतः सहयोगं कुर्यात् इति, येन पर्यावरण संरक्षणे मिलित्वा कार्यं संभवेत् इत्यसौ उक्तवान्। जो दिल्ली में प्रदूषण की भयानक समस्या हर साल पैदा होती है, उससे निपटने के लिए एक महत्वपूर्ण बैठक का आयोजन हुआ। पिछले साल से इस साल तक पराली जलाने की घटनाओं में पंजाब में 35% कमी आई है, हरियाणा में 21% कमी आई है। 2017 के मुकाबले पराली जलाने की घटनाओं में भी 51% से ज्यादा कमी आई है। तो एक तो व्यापक पैमाने पर जन जागरण, अभी अभियान चल रहा है, उसको और प्रभावी ढंग से हम कैसे चलाएं मिलके केंद्र और राज्य, उसका प्रयत्न करेंगे।
दिल्लीस्थस्य इन्द्रप्रस्थ सूचना प्रौद्योगिकी संस्थानस्य 13 दीक्षान्तसमारोहः ह्यः अनुष्ठितं गतः। भारतीयान्तरिक्षानुसन्धानसङ्घटनस्य अध्यक्षः डॉक्टर एस् सोमनाथः दीक्षान्तसमारोहे एतस्मिन् मुख्यातिथित्वेन उपस्थितः अभवत्। अत्र इन्द्रप्रस्थ सूचना प्रौद्योगिकी संस्थानस्य कुलपतिः दिल्ल्याः उपराज्यपालः वी के सक्सेना इत्यसौ च उपस्थितौ आस्ताम्। ऐषमः सत्रस्य 45,अधिक-700 संख्याकेभ्यः छात्रेभ्यः तावत् उपाधयः अत्र प्रदत्तं गताः। तावदत्र भारतीय अन्तरिक्षानुसन्धानसङ्घटनाध्यक्षः डॉक्टर एस् सोमनाथः छात्रान् सम्बोधयन् न्यरूपयत् यत् देशस्य अर्थव्यवस्थां शीर्षस्थानं यावत् प्रापयितुं शैक्षणिकसंस्थासु उत्कृष्टशोधकार्याणि समाचरणीयानि इति। भारतीय क्रिकेट दलस्य भूतपूर्वः नायकः चेन्नई सुपर किंग्स इत्येतस्य समूहस्य अभूतपूर्वक्रीडकः सर्वत्र प्रसिद्धः च महेन्द्र सिंह धोनी इत्यसौ झारखण्ड विधानसभा निर्वाचने नूतनभूमिकायां दृश्यमानः भवेत्। झारखण्डे आगामि निर्वाचनम् अभिलक्ष्य झारखण्डस्य निर्वाचनायोगेन असौ मुखपुरुषत्वेन घोषितः अस्ति। झारखण्ड विधानसभा निर्वाचनक्रमे मतदातृवर्गीय जागरूकतार्थं जायमाने अभियानकार्यक्रमे असौ भागं भजेत। झारखण्डस्य मुख्य निर्वाचनाधिकारी के रविकुमारः आयोजिते वार्ताहरसम्मेलने अवदत् यत् महेन्द्र सिंह धोनी इत्यसौ स्वयमेव मतदातृवर्गीय जागरूकताभियाने भागं ग्रहीतुम् उपक्रमं कृतवान् अथ निर्वाचनायोगाय एतत् सम्बद्धं पत्रं समर्पितवान्। तावत् निर्वाचनायोगस्य मतं यत् महेन्द्र सिंह धोनी रूप प्रसिद्धव्यक्तित्वसङ्गत्या मतदानप्रतिशततायां वृद्धिः सम्भवेत् इति। तृतीयं महाकुम्भसम्मेलनं नवम्बर मासस्य 25 दिनाङ्कतः 27 दिनाङ्कपर्यन्तं प्रयागराजस्थिते मोतीलाल नेहरू राष्ट्रीय प्रौद्योगिकी संस्थाने आयोक्ष्यते। एतस्मिन् सम्मेलने देशविदेशेभ्यः विशिष्टातिथयः विद्वांसः गणमान्यजनाः च सहभागं करिष्यन्ति। एतस्य कार्यक्रमस्य उद्देश्यं 25,200 पूर्वं व्यापकविमर्शविचारविनिमय सांस्कृतिकादानप्रदानादिद्वारा समाजस्य विविधवर्गाणां संयोजनमस्ति। ध्येयमिदं यत् एतस्मिन् सम्मेलने पूर्वोपराष्ट्रपतिः एम वेंकैया नायडू अनेकेषां राज्यानां राज्यपालाः मुख्यमन्त्रिणः केन्द्रराज्यप्रशासनानां मन्त्रिणः सांस्कृतिकमन्त्रालयस्य वरिष्ठाधिकारिणः च सहभागं करिष्यन्ति इति। भारतीय विद्वत् परिषदः पर्यायश्री पुत्तिगे मठस्य केन्द्रीय संस्कृत विश्वविद्यालयस्य च संयुक्तोपक्रमे तत्त्वनगर्याम् उडुपी कृष्णमठे 51तमं त्रिदिवसीयम् अखिल भारतीय प्राच्यविद्या सम्मेलनम् आयोजितं गतम्। भारतस्य बौद्धिकेतिहासिकस्थूलभूतायाम् उडुपीनगर्यां संस्कृतजगतः विविधाध्यात्मिकधार्मिकक्षेत्रेभ्यः आगताः विद्वांसः भारतीयसंस्कृतेः संस्कृतशास्त्रीयाणां विषयाणां विविधशाखानां च विज्ञाः अथ संस्कृतम् आश्रित्य एव शोधाध्ययनरताः विभिन्नराज्यानां छात्राः सम्मिलिताः जाताः। हरिद्वारम् अयोध्या काशी उडुपी इत्यादि नगर्यः देशस्य आध्यात्मिकराजधानीत्वेन वक्तुं शक्याः अथ उत्तरवर्ति दक्षिणवर्ति भारतभूभागयोः सङ्गमत्वेन एतस्य विशेषसम्मेलनस्य प्रशंसां विधाय पर्यायश्रीपुत्तिगे पीठाधीश्वरः श्री सुगुणेन्द्रतीर्थस्वामिवर्यः अपि निजविचारान् अत्र प्रकटितवान्। दक्षिणभारते उडुपी क्षेत्रे इदम् अपूर्वतया सम्मेलनं यत् सञ्जातं तत् अत्यन्तम् ऐतिहासिकम् इति वयं भावयामः। उत्तरदक्षिणयोः सङ्गमः भारतस्य पुरोभिवृद्धेः मूलकारणम् इति वयं चिन्तयामः। अखिल भारतीय प्राच्य विद्या सम्मेलने देशस्थ संस्कृत विश्वविद्यालयानां धुरीणत्वं भजमानाः अनेके कुलपतयः अपि उपस्थिताः भूत्वा सर्वान् प्रेरितवन्तः। तत्र केन्द्रीय संस्कृत विश्वविद्यालयस्य कुलपतिः श्रीनिवास वरखेडिः सम्मेलनस्य एतस्य समायोजनैतिह्यं किं वा भण्डारकर दाण्डेकर भाटे सदृशान् जनान् संस्मार्य विशेषसम्मेलनस्य उत्कृष्टम् उद्देश्यजातं सारयितुं सर्वान् अभिप्रेरितवान्। All India Oriental Conference, the great stalwarts like Bhandarkar, Dandekar and Professor Bhate and many others, they have set a clear path for all of us. We need to continue that tradition. तावत् ओरियेण्टलिज्म इत्येषः शब्दविशेषः न इतः परं प्रयोक्तव्यः यतः आङ्ग्लेयादिभिः सारितम् उपनिवेशपरं विचारजातमेव एतेन संस्मार्यते इत्यपि विचारक्रमे दिनेशकामतवर्येण सबलम् उक्तम्। अस्य सम्मेलनस्य
यशः अंशत्रये व्यक्तः भवेत्। प्रथमम् ओरियंटल इति शब्दः अस्माकम् उपरि वैदेशिकैः आरोपितः शब्दः। आङ्ग्लभाषायां वदन्ति लॉक स्टॉक एंड बैरल इत्युक्ते निश्शेषरूपेण ओरियंटल शब्दः ओरियंटल माइंडसेट कॉलोनियल माइंडसेट गच्छेत्। सम्मेलनस्य एतस्य आयोजनानुषङ्गेण विविधसांस्कृतिकप्रस्तुतयः अपि आयोजिताः अभवन्। विशिष्य गाननाटकसम्बद्धेन प्रस्तुतिद्वयेन तु भारतीयसांस्कृतिकवैविध्यं संस्कृतं सर्वसमक्षं भव्यतया पुरस्कृतं जातं। तावत् साक्षात्कुर्वन्तु भवन्तः अपि। दर्शनम च कारयन्ति गृहस्थाः। हम तो आपके साथ 24 घंटे घूमते रहते हैं, हमारा भी निष्क्रमण हो गया क्या धरती में? अरे युवयोस्तु पालितः एक निष्क्रमणं जातं यदर्थं मम शिरसि इदानीमपि ताण्डवम् आचरतः। एतेन सह एव एतद्वार्तासंस्करणम् अधुना समाप्यते। वयं पुनरपि वार्ताप्रसारणार्थम् आगमिष्यामः। तावत् नमो नमः।